ब्रह्माकृतम्। ब्रह्मोवाच जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्ता वै प्रीणनाय च पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इहलोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्ता वै प्रीणनाय च पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप। व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवयेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां। निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप। व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवयेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं। प्रियाहीनो लभेत प्रियां निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप। व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप। व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इहलोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इहलोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया मायेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप व्यक्ताव्यक्त निरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरा मृत्युभयादिहरण शरण पञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधन। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्वाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां। निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया माहेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्तसाक्षी स्वरूप। व्यक्ताव्यक्तनिरञ्जन भारावतारन करुणानर्व शोकसेतापग्रसन जरामृत्युभयादिहरण शरणपञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधना। ॐ नमोऽस्तु ते। सर्पाधिष्ठातृदेवायेत् युक्तवा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्वाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां। निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया माहेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्तसाक्षी स्वरूप। व्यक्ताव्यक्तनिरञ्जन भारावतारन करुणानर्व शोकसेतापग्रसन जरामृत्युभयादिहरण शरणपञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधना। ॐ नमोऽस्तु ते। सर्पाधिष्ठात्रिदेवयेत् युक्त्वा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां। निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्। ब्रह्मोवाच। जय जय जगदीश वन्दितचरण निर्गुण निराकार स्वेच्छामय भक्तानुग्रह नित्यविग्रह। गोपवेश मायया माहेश सुवेश सुशीलशान्त सर्वकान्त दान्त नितान्त ज्ञानानन्द परात्परतर प्रकृतेः। परसर्वान्तरात्मरूप निर्लिप्त साक्षी स्वरूप। व्यक्ताव्यक्तनिरञ्जन भारावतारन करुणा नर्व शोकसेतापग्रसन जरामृत्युभयादिहरण शरणपञ्जर भक्तानुग्रहकारक भक्तवत्सल भक्तसञ्चितधना। ॐ नमोऽस्तु ते। सर्पाधिष्ठात्रिदेवयेत् युक्त्वा वै प्रीणनाय च। पुनः पुनरुवाचेदं मूर्छितश्च बभूवः। इति ब्रह्मकृतं स्तोत्रं यः शृणोति समाहितः। तत्सर्पाभीष्टसिद्धिश्च भवत्येव न संशयः। अपुत्रो लभते पुत्रं प्रियाहीनो लभेत प्रियां। निर्धनो लभते सत्यं परिपूर्णतमं धनम्। इह लोके सुखं भुक्त्वा चान्ते दास्यं लभेद्धरेः। अचलां भक्तिमाप्नोति मुक्तेरपि सुदुर्लभाम्।